नमः। मम नाम परमेश्वरः। अद्य वयं भारतस्य संविधानस्य प्रस्तावना प्रस्तुतकरोमि। वयं भारतस्य जनाः भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं धर्मनिरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुं तस्य समस्तान् नागरिकान् च सामाजिकम् आर्थिकं राजनैतिकं च न्यायं विचारस्य अभिव्यक्तेः आस्थाय धर्मस्य उपासनायै च स्वतन्त्रतां प्राप्यन्तं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकतायाः अखण्डतायाः च सुनिश्चयिकां बन्धुतां वर्धयन्तुं कृतदृढसङ्कल्पा अस्याम् अस्मदीयायां संविधानसभायाम् अग्रख्रिस्ताब्दे विकसिताब्दस्य नवचत्वारिंशत्तमे वर्षे नवम्बर् मासस्य षड्विंशतितमे दिने एतेन इदं संविधानम् अंगीकृतम् अधिनियमितम् आत्मर्पितं च कुर्महे। जयतु भारतम्।